श्री अम्बरीष कृतं विष्णुस्तोत्रम्। अम्बरीष उवाच। प्रसीद लोकनाथेश मम नाथ जनार्दन कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्व मनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग कव्यवाह कपालित्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वौदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्व मनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग कव्यवाह कपालित्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वौदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्व मनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग कव्यवाह कपालित्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वौदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्व मनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग कव्यवाह कपालित्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वौदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्व मनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग कव्यवाह कपालित्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वौदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्व मनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग कव्यवाह कपालित्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वौदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वौदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः। अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग। कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वौदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः। अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग। कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वौदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः। अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग। कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वौदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः। अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग। कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वौदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः। अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग। कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वौदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः। अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग। कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः। अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग। कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः। अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग। कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः। अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग। कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। प्रसीद लोकनाथेश मम नाथ जनार्दन। कृष्ण विष्णु जगन्नाथ सर्वलोक नमस्कृत। त्वमादिस्त्वमनादिस्त्वमनन्तः पुरुषः प्रभुः। अप्रमेयो विभुर्विष्णु गोविन्दः कमलेक्षणः। महेश्वराङ्गजो मध्ये पुष्करः खगमः खग। कव्यवाह कपाली त्वं हव्यवाह प्रभञ्जनः। आदिदेवः क्रियानन्दः परमात्मात्मनि स्थितः। त्वां प्रपन्नोऽस्मि गोविन्द जय देवकी नन्दन। जय देव जगन्नाथ पाहि मां पुष्करेक्षण। नान्या गतिस्त्वदन्या मे त्वमेव शरणं मम। इति श्रीलिङ्गम महापुराणे उत्तरभागे पञ्चमाध्यायान्तर्गतम् अम्बरीषकृतं विष्णुस्तोत्रम् श्रीनारायणार्पणमस्तु। ॐ श्रीनारायणाय नमः।